श्रीगणेशाय नमः। अथ श्री सर्वरोगनाशक श्रीसूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री वशिष्ठ ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री सूर्यदेवाय नमः। हृदि सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम्। ओम रथस्थं चिन्तयेत् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृद्धनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् विकर्तन विवस्वान् मार्तण्डो भास्कर रविलोकप्रकाशक श्रीमान् लोकचक्षु ग्रहेश्वर लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्त्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तवृद्धन सर्वदेव नमस्कृत श्री सूर्यदेवार्पणमस्तु।